संभूतं विश्वविद्या विबोधकं विश्ववंद्यं सदा वंदे विश्वाराध्यं जगद्गुरुं। अथ श्रीरुद्राध्यायः। श्रीरुद्राध्यायेन महाभिषेकः। अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप् छन्दः अघोर ऋषिः संकर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवताम् अग्निः क्रतुचरमायामिष्टिकायाग्न् शतरुद्रीयजपाभिषेकयोर्विनियोगः सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवताम् एका गायत्री छन्दः तिस्रोऽनुष्टुभस्तिस्रः पङ्क्तयः सप्तानुष्टुभो द्वे जगत्यौ श्रीपरमेष्ठी ऋषिः श्रीपरमेश्वरप्रीत्यर्थे शतरुद्रीयजपेऽभिषेके च विनियोगः। ॐ अग्निहोत्रात्मनेऽङ्गुष्ठाभ्याम् नमः दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः चातुर्मास्यात्मने मध्यमाभ्याम् नमः निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्याम् नमः सर्वक्रत्वात्मने करतलकरपृष्ठाभ्याम् नमः। ॐ अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषटम् निरूढपशुबन्धात्मने कवचाय हुम् ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषटम् सर्वक्रत्वात्मने अस्त्राय पठम् भूर्भुवःस्वरोमिति दिग्बन्धः। अथ ध्यानम्। आपातालनभस्तलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिःस्फाटिकलिङ्गमौळिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकवारमनिशम् रुद्रानुवाकाञ्जपन् ध्यायेदीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहावसितहिमरुचाभासमाना भुजङ्गैः कण्ठेः कालाकपर्दा कलितशशिकलाश्चण्डकोदण्डहस्ताः त्रक्षारुद्राक्षभूषाः सुललितविभवाः शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम् शुद्धस्फटिकसङ्काशम् शुद्धविद्याप्रदायकम् शुद्धम् पूर्णचिदानन्दम् सदाशिवमहम् भजे। हरः ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते यस्तु धन्वने बाहुभ्यामुतते नमः यात इषुः शिवतमा शिवम् बभूवते धनुः शिवाशरव्या यातवतया नो रुद्रमृडयम् याते रुद्रशिवातनूरघोरा पापकाशिनीम् तया नस्तनुवा शन्तमया गिरिशन्ताभिचाकशीः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाम् गिरित्रताम् कुरु माहि गुंसेः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसे यथा नः सर्वमिज्जगदयक्ष्मगुम् सुमना असतम् अध्यवोचददि वक्ता प्रथमो दैव्योऽभिषकम्
अहेग्च सर्वाञ्जम्बयन् सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुणौत बभ्रुस्सु मङ्गलः एचेमाग्म् रुद्रा अभितो दिक्षुम् श्रिताः सहस्रशो वैशाग्म् हेडयेमहे असव्यो वसर्पते नीलग्रीवो विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यहम् उतैनम् विश्वा भूतानि सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो येयश्च सत्त्वानोऽहम् तेभ्योऽकरम् नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्मयोर्जाम् याश्च ते हस्त इषवः पराता भगवोऽवपम् अवतत्य धनुस्त्वग्ं सहस्राक्षशतेषुधेम् निशीर्यशल्यानाम् मुखा शिवो नः सुमनाभवम् विज्यम् धनुः कपर्दिनो विशल्यो बाणवाग्मुतम् अनेशन्नशेषव आभुरस्य निषङ्गधिः या ते हेतिर्मेडुष्ठमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजम् नमस्ते यस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्मने परिते धन्मनो हेतिरस्मान् वृणक्तु विश्वतः अथो ययिषुधिस्तवारे अस्मिन्निदेहितम् नमस्ते यस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरुषाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः इति प्रथमोऽनुवाकः। ॐ नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवश्यहेत्यै जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नम रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नम उच्चैर्घोषायाक्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः इति द्वितीयोऽनुवाकः। ॐ नमः सहमानाय निव्याधिन अव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणेस्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो नीचेरवे परिचरायारण्यानां पतये नमो नमः श्रुकाविभ्यो जिगाग्सद्भ्यो मुष्णतां पतये नमो नमोऽसिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वानिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमायच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽश्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्चयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः
इति तृतीयो नुवाकः। ॐ नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यसृगृंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहेतृभ्यश्च वो नमो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषाधेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपदिभ्यश्च वो नमः। इति चतुर्थो नुवाकः। ॐ नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीडुष्ठमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्ध्वने च नमो अग्र्याय च प्रथमाय च नम आशवे च जिराय च नम शीघ्र्याय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नम स्रोतस्याय च द्वीप्याय च। इति पञ्चमो नुवाकः। ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुध्नियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम ऊर्वर्याय च खल्याय च नम श्लोक्याय च वस्वन्याय च नमो वन्याय च कक्षाय च नम श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नम शूराय चावभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्विने च कवचिने च नम श्रुताय च श्रुतसेनाय च। इति षष्ठो नुवाकः। ॐ नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम इध्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च। इति सप्तमो नुवाकः। ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च
नमः शंगाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च तारकाय च नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय चालाद्याय च नमः शश्व्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च इत्यष्टमोनुवाकः। ॐ नमः हिरण्याय च प्रपथ्याय च नमः किग्शिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गौहरेष्ठाय च नमो हृदयाय च निमेष्याय च नमः पाग्सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमो ऊर्वर्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपगुरमाणाय चाभिघ्नते च नमः आख्यदते च प्रख्यदते च नमो वक्रिकेभ्यो देवानाग्हृदयेभ्यो नमो वीक्षीणकेभ्यो देवानाग्हृदयेभ्यो नमो विचिन्वत्केभ्यो देवानाग्हृदयेभ्यो नमः आनिर्हतेभ्यो देवानाग्हृदयेभ्यो नमः आमिवत्केभ्यः देवानाग्हृदयेभ्यः इति नवमो नुवाकः। ॐ द्रापे अंधसस्पते दरिद्रं नीललोहितं येषां पुरुषाणामेषां पशूनां माभेर्मारो मे येषां किञ्चनाममतम् याते रुद्रशिवा तनुशिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृणजीवसे इमागं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहेमतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृदी क्षयद्वीराय नमसा विधेमते यश्चंच योश्च मनुरायजे पिता तदस्याम तव रुद्र प्रणीतौ मानो महंतमुत मानो अर्भकं मान वुक्षंतमुत मान वुक्षितं मानो वदे पितरं मोत मातरं प्रिया मानस्तनवः रुद्ररीरिषः मानस्तोके तनये मान आयुषे मानो गोषु मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीरविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पुरुषग्ने क्षयद्वीराय सुम्नमस्मेते यस्तु रक्षाचनो अधिच देव ब्रूह्यदाच न शर्म यच्च द्विबर्राहम् स्तुहिश्रुतं गर्तसदं युवानं मृगन्न भीममुपहत्तुमुग्रम् मृडाजरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निवपन्तु सेनाहम् परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोहम् अवस्थिरा मगवद्भ्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडयम् मीडुष्ठम शिवतम शिवो नः सुमनाभवम् परमे वृक्ष आयुधं निधाय कृत्युं वसान आचर पिनाकं बिभ्रदागहिं विकिरिद विलोहित नमस्ते यस्तु भगवः यास्ते सहस्रग्हेतयोन्यमस्मिन्निवपन्तु ताहं सहस्राणि सहस्रदा बाहुवोस्तव हेतयः
तासामीशानो भगवः पराचीनां मुखाकृतिम् इति दशमोऽनुवाकः। ॐ सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषां सहस्रयोजनेव धन्मानि तन्मसेम् अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधिम् तेषां सहस्रयोजनेव धन्मानि तन्मसेम् नीलग्रीवास्यति कण्ठा शर्वा अथ क्षमाचराहम् तेषां सहस्रयोजनेव धन्मानि तन्वसीम् नीलग्रीवास्यति कण्ठा दिवग्ं रुद्रा उपसृताहम् तेषां सहस्रयोजनेव धन्मानि तन्वसीम् ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताहम् तेषां सहस्रयोजनेव धन्मानि तन्मसीम् ये भूतानामधिपतयो विशिखासः कवर्दिनः तेषां सहस्रयोजनेव धन्मानि तन्वसीम् ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषां सहस्रयोजनेव धन्मानि तन्मसीम् ये पथां पथि रक्षय ऐलब्रीहदायव्युधहम् तेषां सहस्रयोजनेव धन्मानि तन्मसीम् ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणहम् तेषां सहस्रयोजनेव धन्मानि तन्वसीम् य एतावन्तश्च भूयाग्ंसश्च दिशो रुद्रावितस्तिरेम् तेषां सहस्रयोजनेव धन्मानि तन्वसीम् नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षेम् ये दिवि येषामन्नम् वातो वर्षमिषवस्तेभ्योम् दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशो दीचीर्दशो द्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयम् द्विष्मो यच्छनो द्वेष्टितम् मोजम् वेदधामि इत्येकादशोऽनुवाकः। अथ चमकाध्यायः। हरः ॐ अग्नाविष्णु सजोषसेम वर्धन्तु वाङ्गिरहम् द्युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानः च मे व्यानश्च मे सुश्च मे चित्तञ्च मम आधितञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोग्ंसि च मे शरीराणि च मे इति प्रथमोऽनुवाकः। ॐ ज्येष्ठञ्च म आधिपत्यञ्च मे मनुश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वर्ष्मा च मे द्राघुया च मे रुद्धञ्च मे रुद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वशश्च मे त्विशिश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यञ्च मे सुगञ्च मे सुपतञ्च मे रुद्धञ्च मारुद्धिश्च मे क्लृप्तञ्च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे इति द्वितीयोऽनुवाकः। ॐ शञ्च मे मयश्च मे प्रियञ्च मेऽनु कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविञ्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे
सीरंच मे लयश्च मारुतंच मे मृतंच मे यक्ष्मंच मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वंच मे अनमित्रंच मे अभयंच मे सुगंच मे शयनंच मे सूषाच मे सुधिनंच मे इति तृतीयो नुवाकः। ॐ ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतंच मे मधुच मे सग्दिश्च मे सपितिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रंच मा औद्भिद्यंच मे रयिश्च मे रायश्च मे पुष्टंच मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णंच मे पूर्णतरंच मे अक्षितिश्च मे कुयवाश्च मे अन्नंच मे क्षुश्च मे वृहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियंगवश्च मे अणवश्च मे श्यामाकाश्च मे निवाराश्च मे इति चतुर्थो नुवाकः। ॐ अश्वाच मे मृत्तिकाच मे गिरयश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यंच मे यशश्च मे शीशंच मे त्रपुश्च मे श्यामंच मे लोहंच मे अग्निश्च मा आपश्च मे विरुधश्च मे ओषधयश्च मे कृष्टपच्चंच मे अकृष्टपच्चंच मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तंच मे वित्तिश्च मे भूतंच मे भूतिश्च मे वसुच मे वसतिश्च मे कर्मच मे शक्तिश्च मे अर्थश्च मा येमश्च मयितिश्च मे गतिश्च मे इति पञ्चमो नुवाकः। ॐ अग्निश्च मायन्द्रश्च मे सोमश्च मायन्द्रश्च मे सविता च मायन्द्रश्च मे सरस्वती च मायन्द्रश्च मे पूषा च मायन्द्रश्च मे बृहस्पतिश्च मायन्द्रश्च मे मित्रश्च मायन्द्रश्च मे वरुणश्च मायन्द्रश्च मे त्वष्टा च मायन्द्रश्च मे धाता च मायन्द्रश्च मे विष्णुश्च मायन्द्रश्च मे अश्विनौ च मायन्द्रश्च मे मरुतश्च मायन्द्रश्च मे विश्वे च मे देवायन्द्रश्च मे पृथिवी च मायन्द्रश्च मे अन्तरिक्षञ्च मायन्द्रश्च मे दौश्च मायन्द्रश्च मे दिशश्च मायन्द्रश्च मे मूर्धा च मायन्द्रश्च मे प्रजापतिश्च मायन्द्रश्च मे इति षष्ठो नुवाकः। ॐ अगुंसुश्च मे रश्मिश्च मे यदाभ्यश्च मे अधिपतिश्च माम् उपाग्नुंसुश्च मे अन्तर्यामश्च मा ऐन्द्रवायवश्च मे मैत्रावरुणश्च माम् आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च माम् आग्रेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च माम् ऋतुग्रहाश्च मे अतिग्राह्याश्च मा ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च मा आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हारियोजनश्च मे इति सप्तमो नुवाकः। ॐ यद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्णीयाश्च मे सृचश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च माम् उपरवाश्च मे अधिश्रवणे च मे द्रोणकलशश्च मे
वायव्यानि च मे पूत बृच्छम आधवनीयश्च म आग्नेद्रं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे अवभृतश्च मे स्वगाकारश्च मे इत्यष्टमोऽनुवाकः। ॐ अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरिरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्ताम् ऋक्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मम् ऋतुश्च मे व्रतं च मे अहोरात्रयोर्वृष्ट्या बृहद्रतन्तरे च मे यज्ञेन कल्पेताम् इति नवमोऽनुवाकः। ॐ गर्भाश्च मे वत्साश्च मे त्रवीश्च मे त्रवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे षष्ठवाच्च मे षष्ठौही च म उक्षा च मे वशा च म ऋषभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताग्निम् श्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् इति दशमोऽनुवाकः। ॐ एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिगुंशश्च मे त्रयस्त्रिगुंशश्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिगुंशश्च मे षट्त्रिगुंशश्च मे चत्वारिगुंशश्च मे चतुश्चत्वारिगुंशश्च मे अष्टाचत्वारिगुंशश्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इत्येकादशोऽनुवाकः। ॐ इडा देवहोर्मनुर्यज्ञनीर्बृहस्पतिरुक्थामदाने शगुंसेषद्विश्वे देवा सूक्तवाचः पृथिवी मातर्मा माहिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाच मुद्यासगुं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो नुमदन्तु। ॐ शान्तिश्शान्तिश्शान्तिः इति चमकाध्यायेन महाभिषेकः। पुरुषसूक्तेन महाभिषेकः। ॐ सहस्रशीर्षाः पुरुषः सहस्राक्षः सहस्रपादम् स भूमिम् विश्वतो हृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं
उतामृतत्वशेषानहम् यदन्येनातिरोहते एतावानस्य महिमाम् अतो जायाग्निश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवीम् त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवात्पुनः ततो विश्वम् व्यक्रामतम् सासनानसने अभिम् तस्माद्विराडजायतम् विराजोऽधिपूरुषः सजातोऽत्यरिच्यतम् पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषाम् देवा यज्ञमतन्मतम् वसन्तोऽस्यासिराज्यम् ग्रीष्मयध्मशरद्धविः सप्तास्यासन् परिधयहम् त्रिःसप्तः समिधः कृताहम् देवा यद्यज्यम् तन्वानाहम् अवज्ञन् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि प्रोक्षन्नाम् पुरुषम् जातमग्रतहम् तेन देवा अयजन्तम् साध्यारुषयश्च ये तस्माद्यज्ञात् सर्वहुतः संभृतम् वृषदाज्यम् पशुंस्ताग्निश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः रुचः सामानि जज्ञिरे छन्दाग्निंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्तम् एकेचो भयादतः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् व्यददुः कदिधाव्यकल्पयन्नम् मुखम् किमश्यकौ बाहो कौ रूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहोराजन्यकृतः ऊरो तदस्य यद्वैश्यः पद्भ्याग्निम् शूद्रो अजायतम् चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायतम् मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायतम् नाभ्या आसीदन्तरिक्षम् शीर्ष्णोर्द्यौ समवर्ततम् पद्भ्याम् भूमिर्दिश श्रोत्रातम् तथा लोकाग्न् अकल्पयन्नम् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदा जहारम् शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्नम् तेह नाकम् महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः अध्वः सम्भूत पृथिवैरसाच्च विश्वकर्मणः समवर्तताधिम् तस्य त्वष्टा विदद्रूपमेतिम् तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तातम् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते यनायम् प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेदसः यो देवेभ्य आतपतिम् यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः
नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदद्ब्रुवन् यत्स्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्मषे रेश्च ते लक्ष्मीश्च पत्न्यो अहो रात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण ॐ तच्छञ्योरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपदये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिका दुभेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः यद्यत् श्रीभवानी शङ्करार्पणमस्तु अनेन रुद्राभिषेकेण इष्टलिङ्गदेवता प्राणलिङ्गदेवता भावलिङ्गदेवता भगवान् विश्वाराध्यो प्रियताम् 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 ॐ शान्ति शान्ति शान्तिः ब्रह्ममुरारिसुरार्चितलिङ्गम् निर्मलभसितसुशोभितलिङ्गम् जन्मजदुःखविनाशकलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् देवमुनिप्रवरार्चितलिङ्गम् कामदहनकरुणाकरलिङ्गम् रावणदर्पनिवारकलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् शुद्धसुगन्धसुलेपितलिङ्गम् बुद्धिविवर्धनकारणलिङ्गम् सिद्धसुरासुरवन्दितलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् दक्षकुयज्ञविनाशकलिङ्गम् कनकमहामणिभूषितलिङ्गम् फणिपतिवेष्टितशोभितलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गम् पङ्कजहारसुशोभितलिङ्गम् सञ्चितपापविनाशकलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् देवगणावलिसेवितलिङ्गम् भावविवर्धनकारणलिङ्गम् दिनकरकोटिप्रभाकरलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् अष्टदलैपरिवेष्टितलिङ्गम् सर्वसमोद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गम् सुरवनपुष्पसमार्चितलिङ्गम्
परात्परं परमात्मकलिंगं तत्प्रणमामि सदाशिवलिंगं लिंगाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते ओम त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एकबिल्वं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणं ओम शिवाय नमः ओम महेश्वराय नमः ओम शंभवे नमः ओम पिनाकिने नमः ओम शशिशेखराय नमः ओम वामदेवाय नमः ओम विरूपाक्षाय नमः ओम कपर्दिने नमः ओम नीललोहिताय नमः ओम शंकराय नमः ओम शूलपाणये नमः ओम खट्वांगिने नमः ओम विष्णुवल्लभाय नमः ओम शिपिविष्टाय नमः ओम अंबिकानाथाय नमः ओम श्रीकंठाय नमः ओम भक्तवत्सलाय नमः ओम भवाय नमः ओम शर्वाय नमः ओम त्रिलोकेशाय नमः ओम शितिकंठाय नमः ओम शिवाप्रियाय नमः ओम उग्राय नमः ओम कपालिने नमः ओम कामारये नमः ओम अंधकासुरसूदनाय नमः ओम गंगाधराय नमः ओम ललाटाक्षाय नमः ओम कालकालाय नमः ओम कृपानिधये नमः ओम भीमाय नमः ओम परशुहस्ताय नमः ओम मृगपाणये नमः ओम जटाधराय नमः ओम कैलासवासिने नमः ओम कवचिने नमः ओम कठोराय नमः ओम त्रिपुरांतकाय नमः ओम वृषांकाय नमः ओम वृषभारूढाय नमः ओम भस्मोद्धूलित विग्रहाय नमः ओम सामप्रियाय नमः ओम स्वरमयाय नमः ओम त्रिमूर्तये नमः ओम अजनीश्वराय नमः ओम सर्वज्ञाय नमः ओम परमात्मने नमः ओम सोम सूर्याग्निलोचनाय नमः ओम हविषे नमः ओम यज्ञपतये नमः ओम सोमाय नमः ओम पंचवक्त्राय नमः ओम सदाशिवाय नमः ओम विश्वेश्वराय नमः ओम वीरभद्राय नमः ओम गणनाथाय नमः ओम प्रजापतये नमः ओम हिरण्यरेतसे नमः ओम दुर्धर्षाय नमः ओम गिरीशाय नमः ओम गिरीशाय नमः ओम अनघाय नमः ओम भुजंगभूषणाय नमः ओम भर्गाय नमः ओम गिरिधन्वने नमः ओम गिरिप्रियाय नमः ओम कृत्तिवाससे नमः ओम पुराराते नमः ओम भगवते नमः ओम प्रमताधिपाय नमः ओम मृत्युंजयाय नमः ओम सूक्ष्मतनवे नमः ओम जगद्रूपिणे नमः ओम जगद्गुरवे नमः ओम योमकेशाय नमः ओम महासेन जनकाय नमः ओम चारुविक्रमाय नमः ओम रुद्राय नमः ओम भूतपतये नमः ओम स्थानवे नमः ओम अहिर्बुद्न्याय नमः ओम दिगंबराय नमः
ओम अष्टमूर्तये नमः, ओम अनेकात्मने नमः, ओम सात्विकाय नमः, ओम शुद्ध विग्रहाय नमः, ओम शाश्वताय नमः, ओम खंडपरशवे नमः, ओम अजाय नमः, ओम पाशविमोचकाय नमः, ओम मृडाय नमः, ओम पशुपतये नमः, ओम देवाय नमः, ओम महादेवाय नमः, ओम अव्ययाय नमः, ओम पराय नमः, ओम पूषदंतभिदे नमः, ओम अव्यग्राय नमः, ओम दक्षाध्वरहराय नमः, ओम हराय नमः, ओम भगनेत्रहृते नमः, ओम अव्यक्ताय नमः, ओम सहस्राक्षाय नमः, ओम सहस्रपादे नमः, ओम अपवर्गप्रदाय नमः, ओम अनंताय नमः, ओम तारकाय नमः, ओम परमेश्वराय नमः। इति श्री शिवाष्टोत्तरशतनामावलिः। विश्वैकपालाय मङ्गलम् श्री विश्वाराध्याय मङ्गलम् शिव विश्वैकपालाय मङ्गलम् विश्वेशजाताय विश्वादिबीजाय विश्वेशजाताय विश्वादिबीजाय श्री विश्ववन्द्याय मङ्गलम् शिव विश्वैकपालाय मङ्गलम् शिव विश्वैकपालाय मङ्गलम् श्री विश्वाराध्याय मङ्गलम् शिव विश्वैकपालाय मङ्गलम् विश्वैकपालाय मङ्गलम् श्री विश्वाराध्याय मङ्गलम् शिव विश्वैकपालाय मङ्गलम् शिवलिङ्गसङ्गाय मङ्गलम् भवमूलभङ्गाय मङ्गलम् शिव शिवलिङ्गसङ्गाय मङ्गलम् भवमङ्गलाङ्गाय शिवपिङ्गचूडाय भवमङ्गलाङ्गाय शिवपिङ्गचूडाय कवितुङ्गसेव्याय विश्वैकपालाय मङ्गलम् श्री विश्वाराध्याय मङ्गलम् शिव
ద్వైతపాలాయ మంగళం. కాశీపురేశాయ మంగళం కవి కాశీనాథేశాయ మంగళం. కేశాపహారాయ పాశప్రమోచాయ కేశాపహారాయ పాశప్రమోచాయ శీషాదిమాన్యాయ మంగళం శివ విశ్వైకపాలాయ విశ్వారాధ్యాయ మంగళం శివ విశ్వైకపాలాయ మంగళం. శ్రీ విశ్వారాధ్యాయ మంగళం శివ విశ్వైకపాలాయ మంగళం. విశ్వేశజాతాయ విశ్వాదిబీజాయ విశ్వేశజాతాయ విశ్వాదిబీజాయ శ్రీ విశ్వవంద్యాయ మంగళం శివ విశ్వైకపాలాయ మంగళం శివ విశ్వైకపాలాయ.